शक्नुमः आचार्य। आरम्भं करोतु। मतपाठोदो बालानदुनिशितां नियमतां कोऽपि गोपालपोतः पोतैवास्तु नः। श्रीगुरुभ्यो प्राभाकर मतस्य खण्डनं प्रवर्तते ग्रन्थे। तत्र इदं प्राभाकरमिदम् अत्र ग्रन्थकारैः अनूदितं। प्राभाकरैः अर्थापत्तिप्रमाणं तु अङ्गीक्रियते, परन्तु प्रमाणद्वय विरोध रूपम् अर्थापत्तिप्रमाणं तु नाङ्गीक्रियते। अस्मिन् अंशे प्रमाणद्वय विरोधो न संभवति इति नैयायिकैः यदुक्तं तत् तथैवेति प्राभाकरेणापि अङ्गीक्रियते। तथा च प्रमाणद्वयरूप अर्थापत्तिप्रमाणं यदि न संभवति तर्हि किमत्र अर्थापत्तिप्रमाणम् इति चेत् प्राभाकरः अत्र सन्देह एव अर्थापत्तिप्रमाणम्। कीदृशः सन्देहः? प्रकृतस्थले देवदत्तः बहिरस्ति इति अर्थापत्तिप्रमां प्रति कारणीभूतः यः सन्देहः प्रमाणरूपः सः कः इति चेत् जीवनसन्देहः इति उक्तम्। देवदत्तः जीवति वा न वा इति यः जीवनतदभावकोटिकः यः संशयः स एव संशयः प्रकृते प्रमाणम् इति प्राभाकरेण उच्यते। तादृशसन्देहः देवदत्तः बहिरस्ति इत्येवं देवदत्तस्य बहिरस्तित्वं कल्पयति। तस्य इदानीं खण्डनमारब्धं। तत्र च अस्माभिः खण्डने आरब्धेपि तत्र श्लोकद्वयं पठितं, तथापि तत् पुनः स्मारणार्थम् अहं पठामि। तदिदम् उपहसनीयं तथा हि जीवनं यदि सन्दिग्धं गृहाभावनिरीक्षणात् तर्हि तन्निर्णयः कार्यः आप्तवाक्यादिना पुनः इति एकः श्लोकः। अस्य तु अयम् अर्थः उक्तः, यदि अस्य पुरुषस्य देवदत्तं दृष्टुकामस्य देवदत्तस्य गृहम् आगतस्य पुरुषस्य यदि जीवनसन्देहः इति जातः स्यात् तर्हि सन्देहनिवारणार्थं सः तत्र विद्यमानं कञ्चन आप्तं पृच्छेत् देवदत्तः जीवति वा न वा इति। परन्तु सः न पृच्छति, तर्हि तस्य सन्देहो नास्ति इत्यर्थः। एवमेव तत्प्रिया कण्ठसूत्रादिचिह्नसन्दर्शनेन वा, एवमेव सः कण्ठसूत्रादिचिह्नसन्दर्शनम् अन्विषेत्। तादृश यत् अस्य जीवनं ज्ञापयति तादृशं लिङ्गं सः द्रष्टुम् इच्छेत्, परन्तु सः नेच्छति, न च अनेन इदं प्रार्थ्यते। तस्मात् नास्ति एव संशयः। तस्मात् अस्य देवदत्तगृहमागतस्य पुरुषस्य जीवनसन्देहस्तु नास्ति। एतावत् जातम्। किञ्च नास्ति बहिर्भावग्रहः सन्दिग्धजीवनात् मृतत्वस्यापि शङ्कायां बहिरस्ति इति धीः कथम्? पश्यतु, एतावत्पर्यन्तं सन्देहो न संभवति इत्येतत् उक्तम्। सन्देहो न संभवति सन्देहवारकलिङ्गादि अनन्वेषणात् इति उक्तम्। इदानीम् उच्यते तादृशसन्देहो भवति चेदपि कथं तेन सन्देहेन बहिरस्तित्वं कल्पयितुं शक्यते? अत्र पश्यतु, कथं सन्देहः अस्ति? देवदत्तः जीवति वा न वा इति सन्देहः। न जीवति इति सन्देहः इति या कोटिः, तस्य कः अर्थः? मृतो वा इति खलु अर्थः। तर्हि देवदत्तः जीवन् अस्ति वा उत मृतो वा इति यदा सन्देहः अस्ति तदानीं जीवित्वमेव कुतः कल्प्यते, मृतत्वं कुतो न कल्प्यते? तर्हि मृतत्वमपि इदानीं सन्दिग्धमस्ति, जीवित्वमपि सन्दिग्धं, मृतत्वमपि सन्दिग्धं। तर्हि मृतत्वमपि यदा सन्दिग्धं भवति तथा कथं बहिरस्तित्वं कल्पयितुं शक्यते इति आक्षेपः। पश्यतु, किञ्च नास्ति बहिर्भावग्रहः सन्दिग्धजीवनात्। जीवनं यदा इदानीम् अस्य देवदत्तस्य सन्दिग्धं भवति, सन्दिग्धजीवनात् बहिर्भावग्रहः अर्थापत्तिप्रमारूपः भवितुं नार्हति। कुतः? मृतत्वस्यापि शङ्कायां तत्र जीवति न वा इत्युक्ते न जीवति इत्यत्र एका कोटिः वर्तते, मृतत्वकोटिः। तादृशं मृतत्वमपि यदा इदानीं सन्दिग्धं तदानीं बहिरस्तित्वं कथं कल्पयितुं शक्यते? पश्यतु, एवं
यस्मात् जीवति वा नो वा तस्मात् तिष्ठत्यसौ बहिः इति इदम् अत्यन्तम् उपहास्यं वर्तते। पश्यतु, जीवति वा न वा इति अहं न जानामि, तस्मात् बहिरस्ति इति कः कल्पयेत् इति न कोऽपि बुद्धिमान् कल्पयितुम् अर्हति इति कल्पयितुं शक्तः कोपरः गुरुणा विना। गुरुरेव इदं कल्पयितुम् अर्हति, गुरुणा विना न कोऽपि इदं कल्पयितुम् अर्हति। परिहासः। तथा च अत्र अंशद्वयम् उक्तम्। प्रथमं तु संशयरूपम् अर्थापत्तिप्रमाणमेव अत्र न सम्भवति इति एकम् उक्तम्। संशयसम्भवेऽपि सः संशयः बहिर्भावं न कल्पयति इति अंशद्वयम् उक्तम्। इदानीं तृतीयः अंशः अत्र उच्यते। अर्थापत्तिप्रभावेण सर्वं सम्भवतीति चेत् हन्तैवं सर्ववस्तूनाम् अदृष्ट्या नाशसंशये। पश्यतु, अत्र अर्थापत्तिप्रमाणं सन्देहरूपम् अपि अस्तु, तथापि प्रमाणत्वादेव सन्देहस्तु वर्तते, परन्तु अस्य सन्देहस्य प्रमाणत्वादेव सर्वं भवति। तत्र कः क्लेशः? यस्मात् जीवति वा न वा इति न ज्ञायते, तस्मात् बहिरस्ति इति कल्पयितुं शक्यते इति उच्यते चेत् पश्यतु, अर्थापत्तिप्रभावमात्रेण इदं सर्वम् अनुपपत् एतादृशदोषाः वर्तन्ते चेदपि सर्वं सम्भवति इति भवान् वदति। सर्ववस्तूनाम् अदृष्ट्या नाश संशये अन्यत्रास्ति इति निश्चित्य कृतार्थी क्रियतां मनः। पश्यतु, अन्यत्र अन्यस्मिन् स्थले अपि किञ्चित् वस्तु न उपलभ्यते। किञ्चित् वस्तु कुत्रचित् अस्ति इति मत्वा कश्चन तद् वस्तु स्वीकर्तुं कुत्रचित् तत्र आगतः, तत्र न दृश्यते, तर्हि तत् नष्टं न वा इत्यपि तस्य सन्देहो जातः, तद् अस्ति वा नास्ति वा इति तस्य सन्देहो जातः। तादृशस्थले सर्वत्रापि नष्टमपि इदम् अन्यत्, यत्र नष्टं वा न वा तथापि तदन्यत्र स्यात् इति सर्वत्र कल्पयेत्। यस्य यस्य वस्तुनः कुत्रचित् नाशसंशयः जातः, तत्र सर्वत्रापि इदं वस्तु अन्यत्र अस्ति इति कल्पयेत्। परन्तु तादृशं कल्पनं नास्ति। कस्यचित् वस्तुनः कुत्रचित् नाशसंशयः यदा भवति, तदानीं तद् अवश्यम् अन्यत्र अस्ति इति निश्चयः तदुत्तरं जायमानः न दृश्यते। परन्तु तथा कर्तव्यं स्यात् त्वया। अन्यत्रातीति निश्चित्य कृतार्थी क्रियतां मनः इति परिहासः क्रियते। यत्र यत्र नाशसंशयः प्रभाकरस्य भवति, तदा तदा तदुत्तरकाले एव सः अर्थापत्तिप्रमां प्राप्नोति, इदमन्यत्र अस्ति। अतः इदं तु अत्यन्तं परिहासार्हम् एतादृशं प्रमाणं भवितुं नार्हति। यतोहि नाशसंशयमात्रेण बहिरस्तित्वम् अन्यस्य कस्यापि वस्तुनः एवं रीत्या अस्माभिः प्रमीयमाणः न अन्यत्र अस्तित्वं प्रमीयते। अतः अन्यत्र अस्ति इति निश्चित्य कृतार्थी क्रियतां मनः। तस्मात् संदिग्धता तावत् नैव अर्थापत्तिकारणम्। अतः एतादृशदोषाः भवन्ति। प्रायेण दोषत्रयम् उक्तम् इत्येव भवति। एतादृशसन्देहो भवितुं नार्हति, सन्देहे सत्यपि इदं बहिरस्तित्वं कल्पयितुं नार्हति। तत्प्रभावेण इदम् उच्यते चेदपि सर्वत्र यत्र नाशसंशयो भवति तदुत्तरं सर्वत्र अन्यत्र अस्तित्वनिश्चयः भवति। परन्तु तादृश अनुभवस्तु नास्ति इत्येवं दोषत्रयम् उक्त्वा प्राभाकरमतं खण्डितम्। अतः अस्मदुक्तविधा एव अर्थापत्तिः। अतः अर्थापत्तिप्रमाणं अत्र सन्देहरूपं न वक्तव्यं, किन्तु प्रमाणद्वय विरोधरूपम् एव अर्थापत्तिप्रमाणं सर्वैः द्रष्टव्यम्। इदानीम् अस्य अर्थापत्तिप्रमाणस्य द्वैविध्यम् अत्र प्रदर्श्यते ग्रन्थे। सा पुनः द्वयी, दृष्टार्थापत्तिः श्रुतार्थापत्तिश्च इति। तत्र दृष्टार्थापत्तिरुक्ता। अर्थापत्तिप्रमाणमपि द्विविधं भवति। यत्र कश्चन अर्थः दृष्टः अवगतः, तत्र च यदि अनुपपत्तिरस्ति तद्वशात् यदि किञ्चित् उपपादकं कल्प्यते तत्र दृष्टार्थापत्तिः। यथा इदानीम् उक्तं स्थलं जीवनरूपं जीवनं क्वचित् जीवति इति अयमर्थो दृष्टः, प्रमाणेन अवगतः। तादृश अर्थः अनुपपन्नः सन् पदार्थान्तरं कल्पयति, अन्यत्र अस्तित्वं कल्पयति इति इयं दृष्टार्थापत्तिः। इतः परं श्रुतार्थापत्तिरुच्यते। श्रुतार्थापत्तिर्नाम का इति चेत् श्लोके एव उच्यते आचार्यैः। यत्र तु अपरिपूर्णस्य वाक्यस्य
अन्वयसिद्धये शब्दः अध्याह्रियते तत्र श्रुतार्थापत्तिरिष्यते इति श्लोकः। एकं किञ्चित् वाक्यम् इदं प्रकरणमस्ति। द्वौ पुरुषौ स्तः। एकः पुरुषः द्वौ पुरुषौ किञ्चित् गृहात् बहिः आगच्छतः तत्र एकः अपरं प्रति वदति द्वारं द्वारम् इति। तदानीम् अस्य पुरुषस्य वाक्यं शृण्वन् अयं पुरुषः द्वारस्य आवरणं करोति इति स्थितिः। तर्हि इदानीम् अत्र द्वारं द्वारम् इत्येव वाक्यं प्रयुक्तवान् अयं, तथापि आवरणम् अयं कृतवान्। अस्य पुरुषस्य आवरणे तात्पर्यमस्ति इति अवगत्य सः तत्र द्वारस्य आवरणं करोति, पिधानं करोति। तर्हि अत्र स्थले श्रुतार्थापत्तिप्रमाणं प्रवर्तते। कथम् इति चेत् पश्यतु, अत्र इदं वाक्यं यः शृणोति तस्य शाब्दबोधः जातः इति वक्तव्यम्। शाब्दबोधः जातश्चेत् प्रमाणम् अपेक्षितं, शब्दप्रमाणम्। तर्हि अत्र द्वारकर्मक आवरणरूपशाब्दबोधः अस्य जातः इति वक्तव्यम्। परन्तु आवरणवाचकः शब्दः न प्रयुक्तः अस्ति। द्वारवाचकः शब्दः प्रयुक्तः, परन्तु आवरणवाचकः शब्दः अत्र न प्रयुक्तः अस्ति। तर्हि आवरणवाचकः शब्दः अत्र अध्याह्रियते। आवरणवाचकशब्दः कथम् अध्याह्रियते इति चेत् अत्र श्रुतार्थापत्तिप्रमाणेन अत्र अध्याह्रियते इति उच्यते। इति सामान्यतः मया उक्तम्। इतः परं पङ्क्तिं पठित्वा एव विशेषतः अस्य विवरणं करोमि। सामान्यतः श्लोकस्य अर्थमहम् इदानीं वदामि। यत्र तु अपरिपूर्णस्य वाक्यस्य, अपरिपूर्णं वाक्यम् अस्ति प्रकृते। द्वारं द्वारम् इति इदं वाक्यम् अपरिपूर्णं वाक्यम्। यतोहि अस्मात् वाक्यात् द्वारम् आप्रियताम् इत्याकारकशाब्दबोधः अपेक्षितः अस्ति श्रोतुः। तया बुद्ध्या एव इदं वाक्यम् उच्चारितं, परन्तु आवरणवाचकशब्दस्तु न प्रयुक्तः इति कृत्वा इदं वाक्यम् अपरिपूर्णं वाक्यम्। अतः अपरिपूर्णस्य वाक्यस्य इत्युक्ते द्वारं द्वारम् इति वाक्यस्य अन्वयसिद्धये, अन्वयः शाब्दबोधः, द्वारम् आप्रियताम् इत्याकारकः यः शाब्दबोधः तादृशशाब्दबोधसिद्धये, तादृशशाब्दबोध उत्पादनाय शब्दः अध्याह्रियते। आप्रियताम्, इधेहि इत्यादि यत्किञ्चित् शब्दः अध्याह्रियते तत्र श्रुतार्थापत्तिरिष्यते। तादृश अध्याहारः कथं क्रियते? श्रुतार्थापत्तिप्रमाणवशः इति सामान्यतः श्लोकस्य अर्थः उक्तः। इदानीम् अस्माभिः अत्र श्रुतार्थापत्तिप्रमाणं कथम् अस्ति वा इति इदं निरूपणीयमस्ति। तर्हि अर्थापत्तिप्रमाणं नाम प्रमाणद्वयविरोधः इति। तत्रापि एकं प्रमाणं साधारणप्रमाणं भवेत्, अपरं च प्रमाणम् असाधारणप्रमाणं भवेत्। तयोश्च विरोधो भवेत्। तदानीम् अर्थापत्तिप्रमाणं सम्पन्नं भवति। अस्ति अत्र साधारणं प्रमाणम्। अस्तु, किमत्र साधारणं प्रमाणं? यथा द्वारं द्वारमित्यस्मिन् वाक्ये अन्वयसिद्ध्यर्थं शब्दगम्येन आवरणाद्यर्थान्तरेण भवितव्यम् इति यत् ज्ञानम् अस्य पुरुषस्य जातम् इदमेव साधारणप्रमाणम् इति उच्यते। पश्यतु, द्वारं द्वारम् इत्यस्मिन् वाक्ये अन्वयः अपेक्षितः अस्ति। पदार्थानां परस्परम् अन्वये सति शाब्दबोधो भवति। तत्रापि पदार्थानां परस्परम् अन्वयः कथं भवति? योग्य आकांक्षावशात् भवति। तर्हि आकांक्षावशात् परस्परम् अन्वयः कयोः अर्थयोः इति चेत् शब्देन उपस्थितयोः अर्थयोः। शाब्दी आकांक्षा शाब्देनैव परिपूर्णा भवति, उपशान्ता भवति। तर्हि अन्येन केनचित् प्रमाणेन उपस्थितः अर्थः शाब्दबोधे न भासते इत्येव अनुभवः। तर्हि शब्दं श्रुत्वा कश्चन अर्थः अवगतः, तत्र च यदि काचित् आकांक्षा अस्ति तर्हि सा आकांक्षा यदि उपशामनीया तर्हि अर्थान्तरम् अपेक्षितं चेत् तदपि अर्थान्तरं शब्देन उपस्थितं भवेत् अवश्यम् इति। तादृशव्याप्त्या अनुमानप्रमाणेनैव एतादृशम् अनुमितिरूपं ज्ञानमस्य भवितुमर्हति। द्वारं द्वारम् इत्यस्मिन् वाक्ये अन्वयसिद्ध्यर्थं
शब्दगम्येन आवरणाद्यर्थान्तरेण भवितव्यम्। तर्हि इदमेकं साधारणं प्रमाणम्। अवश्यं कश्चन शब्दः भवेत्, तदानीं शब्दगम्यः अर्थः सिद्ध्यति, तदानीं शाब्दबोधः अग्रे भवति इति आशयः। अस्तु, असाधारणं प्रमाणं किम् इति चेत् श्रुतशब्दानुपलम्भेन शब्दः न उपलभ्यते। अस्मिन् वाक्ये आवरणवाचकः शब्दः, आव्रियताम् इति शब्दः, पिधेहि इति शब्दः न उपलभ्यते। न उपलभ्यते तर्हि यदि उपलभ्यते तर्हि श्रूयेत, यदि स्यात् तर्हि अवश्यं श्रूयेत, परन्तु न श्रूयते तर्हि नास्ति एव इदं पदम् अस्मिन् वाक्ये। तर्हि अत्र अयं शब्दः न उपलब्धः अस्ति। तर्हि इदानीम् इदम् असाधारणं प्रमाणं वर्तते। तर्हि अनेन असाधारणप्रमाणेन इदानीं बाधो जातः। यतोहि अवश्यं शब्देन भवितव्यमासीत्, परन्तु शब्दः नास्ति इति अनयोः प्रमाणयोः इदानीम् अस्ति बाधः। इति अश्रुतशब्दगम्यत्वेन आवरणाद्यर्थः कल्पनीयः अस्ति। तथा च एवं रीत्या यदा बाधो भवति तदानीम् अयं पूर्वं शब्दः तेन अश्रुतोपि अत्र कल्पनीयः अस्ति। अश्रुतोपि शब्दं कल्पयित्वा तादृशशब्देन आवरणरूपः अर्थः गम्यते इत्येवम् अयं कल्पयति इति स्थितिः। तथा च अत्र शब्दकल्पनारूप अर्थापत्तिप्रमा अत्र अस्ति इत्यर्थः। तदेव अग्रे उच्यते। तत्र च शब्देन सहैव आवरणाद्यर्थकल्पनोद्युक्तः शब्दादेव अर्थावगतेः लाघवतः शब्दमेव कल्पयति इति उच्यते। पश्यतु, एतादृश शाब्दबोधसिद्ध्यर्थम् अत्र अर्थाध्याहारेण सह शब्दाध्याहारं यदि कल्पयामः तर्हि गौरवं। तर्हि शब्दकल्पना मात्रम् अत्र पर्याप्तं। शब्दकल्पनायां कृतायां तस्मात् अर्थोपस्थितिर्भवति, तेन इदानीम् अन्वयसिद्ध्यर्थं पदार्थः उपस्थितो भवति इति अग्रे शाब्दबोधो भवति। अतः अर्थेन सह शब्दः न अध्याहर्तव्यः, शब्दाध्याहारमात्रं पर्याप्तं लाघवः इति अयं लाघवरूपः अंशः अत्र उच्यते। तत्र च शब्देन सहैव आवरणाद्यर्थकल्पनोद्युक्तः कश्चन यदि उद्युक्तः स्यात्, कथं शब्दसहित अर्थस्य कल्पनं यदि क्रियेत, तादृशकल्पनायां यदि उद्युक्तः यदा लाघवज्ञानं यदि तस्य जायते तर्हि लाघवज्ञानवशात् सः किं कल्पयति? शब्दसहितम् अर्थं न कल्पयति, शब्दमात्रमेव कल्पयति। यतोहि शब्दः कल्प्यते चेत् इदानीं प्रमाणं सिद्धं भवति, तेन प्रमाणेन इदानीम् अर्थः अपि उपस्थितो भवति, अग्रे शाब्दः। सेयं शब्दकल्पनारूपा श्रुतार्थापत्तिः। अतः श्रुतार्थापत्तिप्रमा अत्र शब्दकल्पनारूपा अस्ति। अयमेव विशेषः अत्र श्रुतार्थापत्तिप्रमाणस्य। अन्यस्य दृष्टार्थापत्तेः प्रमेयकल्पकत्वमस्ति। प्रमेयं कल्पयति दृष्टार्थापत्तिः, तत्र बहिरस्तित्वम् इति किञ्चित् प्रमेयं, तादृशं प्रमेयं कल्पयति दृष्टार्थापत्तिः। श्रुतार्थापत्तिस्तु प्रमाणं कल्पयति। अयं श्रुतार्थापत्तिः दृष्टार्थापत्तितः विशेषः। गुरुस्तु आवरणाद्यर्थस्य इतः परं गुरुमतस्य अनुवादः तस्य खण्डनं च अस्मिन् अंशे। गुरुस्तु आवरणाद्यर्थस्यैव कल्प्यतया शब्दकल्पनाभावात् श्रुतार्थापत्तिर्नास्ति इत्याह। गुरोः मतं किं वर्तते इति चेत् अर्थाध्याहारमात्रं पर्याप्तं, शब्दाध्याहारस्तु अपेक्षितः इति गुरुः वदति। तर्हि इदानीं तन्मते किं नास्ति? शब्दकल्पनं नास्ति, आवरणरूपः। द्वारं द्वारम् इति वाक्यं यत्र प्रयुज्यते तस्मिन् स्थले आवरणरूपः अर्थः एव अध्याह्रियते, तस्य तद्वाचकः शब्दस्तु नाध्याह्रियते। तर्हि तत् कल्पनम् अत्र नास्ति। अतः श्रुतार्थापत्तिरेव इदानीं तन्मते नास्ति इत्याह। श्रुतार्थापत्तिर्नास्ति इत्याह। तन्न सम्यक्, इदं न सम्यक्। कुतः? स तु शब्दप्रतिपन्नस्यैव अन्वयसाधनात् पूर्वमेव मूकीकृतः। अस्य निरासस्तु पूर्वमेव कृतः। कस्मिन् अंशे? शब्दप्रतिपन्नः शाब्दबोधे यदि कश्चन अर्थः भायात्, द्वयोः संसर्गः यदि भायात्, तर्हि द्वावप्यर्थौ शब्देन उपस्थितौ भवेताम्, अन्यथा अनयोः संसर्गः शाब्दबोधे न भातुमर्हति।
अतः शब्दप्रतिपन्नः यः अर्थः तस्य संसर्गः शब्दप्रतिपन्नेन अन्येन अर्थेन सह शाब्दबोधे भासते इत्येव नियमः वर्तते। तर्हि यदि अर्थमेव कल्पयेत् यदि अयं प्राभाकरः तर्हि तस्य इदानीं शब्दप्रतिपन्नः आवरणरूपः अर्थः नास्ति इति कृत्वा अयम् अस्य आवरणरूपार्थस्य शब्दाप्रतिपन्नत्वादेव हानं न स्यात्। तथा च एतादृशस्थले अर्थाध्याहारमात्रेण शाब्दबोधः न उपपादयितुं शक्यते। अवश्यं शब्दः कल्पनीयः अस्ति, शब्दः इति कल्पनीयः अस्ति, श्रुतार्थापत्तिरेष्टव्या एव इति आशयः। किञ्च यदि वाक्यपूरणार्थम् अर्थम् एव कल्पयते, इदानीम् अत्र दोषान्तरमपि इदानीं समुच्चीयते। अत्र प्राभाकरमते दोषान्तरं समुच्चीयते। किञ्च यदि वाक्यपूरणार्थम् अर्थ एव कल्प्यते तर्हि सूर्याय जुष्टं निर्वपामि इत्यादौ सूर्यरूपः अर्थः एव ऊहितव्यः, न तु सूर्याय इति पदकल्पनं स्यात्। अत्र इदं किञ्चित् संक्षेपेण किञ्चित् कश्चन प्रमेयविशेषः वक्तव्यः अस्ति। अत्र यागयोः अस्ति किञ्चित् वैविध्यं, प्रकृतियागः विकृतियागः इति। सामान्यतः अत्यन्तम् आपाततः यावदत्र अपेक्षितं तावदहम् एतद् विषये वदामि। प्रकृतियागो नाम यत्र यस्य यागस्य समग्राणि अङ्गानि उपदिष्टानि सः यागः प्रकृतियागः। यागः कर्तव्यश्चेत् तस्य अङ्गानि अनुष्ठातव्यानि प्रधानेन सह। यत्र समग्राणि अपि अङ्गानि उपदिष्टानि वर्तन्ते, उपदेशादेव लभ्यन्ते, सः यागः प्रकृतियागः इति उच्यते। इदानीं तथा तादृशोऽपि केचन तादृशाः अपि यागाः वर्तन्ते यत्र समग्राणि अङ्गानि न उपदिष्टानि, किन्तु अन्येभ्यः यागेभ्यः अङ्गानि स्वीकर्तव्यानि। तर्हि यत्र समग्राणि अङ्गानि न उपदिष्टानि तादृशोऽपि यागः वर्तते, तादृशः यागः विकृतियागः इति उच्यते। तथा च समग्राङ्ग उपदेशः यत्र वर्तते सः प्रकृतियागः, यत्र समग्राङ्ग उपदेशः नास्ति सः विकृतियागः इति स्थितिः। इदानीम् अत्र अस्ति कश्चन प्रकृतियागः, दर्शपूर्णमासयागः। तत्रापि तदङ्गभूतः तदन्तर्गतः आग्नेययागः। अत्र आग्नेययागः इति कश्चन अस्ति प्रकृतियागः। तत्र एकः मन्त्रः अस्ति, अग्नये जुष्टं निर्वपामि इति कश्चन मन्त्रः। अस्यैव आग्नेययागस्य अस्ति कश्चन विकृतियागः, शौर्ययागः। शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इति वाक्येन विहितः शौर्ययागः अस्य विकृतियागः वर्तते। तर्हि विकृतियागो नाम कीदृशो भवति? यत्र अङ्गानि न सन्ति चेत् इतरस्मात् यागात् अङ्गं स्वीकरोति। इदानीम् अयं यः शौर्ययागः सः आग्नेययागस्य विकृतियागः इति कृत्वा स्वस्य कृते अपेक्षितम् अङ्गं प्रकृतियागात् स्वीकरोति। इदानीं निर्वापरूपः मन्त्रः, निर्वापरूप अर्थप्रकाशकः एकः मन्त्रः अस्ति आग्नेययागे। कः मन्त्रः? अग्नये जुष्टं निर्वपामि इत्ययं मन्त्रः। तर्हि अयं मन्त्रः विकृतियागं प्रति आगच्छति। विकृतियागः कः? शौर्ययागः। परन्तु एकः क्लेशः अस्ति। अत्र प्रकृतियागे अयं निर्वापमन्त्रः यः वर्तते तत्र अग्निवाचकः शब्दः अस्ति, यतोहि तत्र अग्निरेव देवता। परन्तु अयं मन्त्रः यदा अत्र अपेक्षावशात् विकृतियागं प्रति आगच्छति तदानीम् अत्र अग्निवाचकस्य शब्दस्य किञ्चित् प्रयोजनं नास्ति। प्रयोजनं नास्ति इति तावन्मात्रं न, अत्र प्रकृतां देवतां न प्रकाशयति च। यतोहि विकृतियागे देवता वर्तते सूर्यः, तर्हि तादृशसूर्यं न प्रकाशयति इति कृत्वा अत्र मीमांसकाः किं वदन्ति? अत्र ऊहः कर्तव्यः इति मीमांसकाः वदन्ति। पदान्तरप्रक्षेपः ऊहः। विद्यमानम् एकं पदं निष्कास्य पदान्तरम् अत्र प्रक्षिप्यते। इदानीम् अत्र अग्निपदं निष्कास्यते, तत् न उच्चार्यते। तस्मिन् स्थाने इदानीं सूर्याय जुष्टं निर्वपामि इति एवं सूर्यपदम् अत्र उच्चार्यते इति स्थितिः। अयमेव पदान्तरप्रक्षेपरूपः ऊहः इति पारिभाषिकः पदार्थः ऊहः इति उच्यते। तर्हि ऊहः क्रियते
इति अस्ति मीमांसकानां कश्चन निर्णयः। यदा मन्त्रः प्रकृतियागात् विकृतियागं प्रति आगच्छति तदानीं तत्र विकृतियागस्य या देवता वर्तते तद्वाचकः शब्दः तत्र प्रक्षेप्तव्यः इति अस्ति मीमांसकानां निर्णयः। प्राभाकराणामपि अस्ति अयं निर्णयः, भाट्टानामपि अस्ति, सर्वैः इदम् अङ्गीक्रियते। परन्तु एतादृशः यः ऊहपदार्थः पदान्तरप्रक्षेपरूपः, सः पदान्तरप्रक्षेपरूपः ऊहः इदानीं प्राभाकरेण न कर्तव्यं स्यात्, ऊहः कर्तव्यो न स्यात् इति आक्षेपः क्रियते। यदि वाक्यपूरणार्थम् अर्थ एव कल्प्यते, वाक्यस्य पूर्णार्थं वाक्यात् अन्वयसिद्धये यदि अर्थ एव कल्प्यते, पदं न कल्प्यते, तर्हि किं स्यात्? सूर्याय जुष्टं निर्वपामि इत्यादौ सूर्यरूपः अर्थ एव ऊहितव्यः। अर्थस्य एव ऊहः अस्तु, अर्थस्य स्मरणमस्तु, पदमन्यत् किमर्थं प्रक्षिप्यते त्वया? तर्हि पदान्तरं यदि अत्र प्रक्षिप्यते तर्हि तस्य कः अर्थः? प्रकृते अन्वयसिद्धिरपेक्षिता अस्ति, प्रकृतदेवतायाः वाक्यात् प्रकाशः इष्यते, तर्हि प्रकृतदेवतायाः वाचकः शब्दः उच्चारणीयः इति खलु अर्थः। तर्हि परन्तु त्वया किं क्रियते? त्वयापि उच्चारणं क्रियते एव, पदान्तरप्रक्षेपः त्वयापि क्रियते एव, अतः त्वयापि पदाध्याहारः एव कर्तव्यः भवति, न तु अर्थाध्याहारः। अर्थाध्याहारमात्रमेव यदि क्रियेत तर्हि ऊहः न कर्तव्यः स्यात्, परन्तु ऊहः क्रियते, तस्मात् पदमेव अध्याहर्तव्यम् इति आशयः। तर्हि सूर्याय जुष्टं निर्वपामि इत्यादौ सूर्यरूपः अर्थः एव ऊहितव्यः, न तु सूर्याय इति पदकल्पनं स्यात्, परन्तु अस्ति पदकल्पनं, तस्मात् अस्ति श्रुतार्थापत्तिः इति आशयः भट्टस्य। तदुपरि सः पृच्छति, तथा ननु प्रकृतौ पदार्पित एव अयम् अंशः दृष्टः इति विकृतावपि पदं कल्प्यम्। अयं प्राभाकरः वदति तथा न, प्रकृतौ किं दृष्टमस्ति, तथा अहं श्रुतार्थापत्ति प्रमाणवशात् अत्र इदं कल्पयामि इति न। पश्यतु, प्रकृतौ किं दृष्टमस्ति? यागाङ्गभूत देवतावाचक शब्दवत्वेनैव वाक्यं देवतां प्रकाशयति इति दृष्टमस्ति, तथैव तस्य दर्शनमस्ति। तर्हि प्रकृतयागाङ्गभूत देवतावाचक शब्दवत्वेन वाक्यस्य प्रकृतौ इदं दृष्टमस्ति इति कृत्वा अत्रापि तथैव अस्तु। तर्हि तादृशम् इदम् अत्र लब्धुम् अत्रापि इदं प्रकृतदेवतावाचक शब्दः अपेक्षितः अस्ति, तावन्मात्रेण कल्प्यते। इदं श्रुतार्थापत्तिप्रमाणवशात् वा अन्वयसिद्ध्यर्थं वा, इदमेव प्राभाकरस्य मुख्यम्, अन्वयसिद्ध्यर्थम् अहम् इदं न कल्पयामि, किन्तु एतादृशः कश्चन स्वभावः दृष्टः अस्ति, तर्हि दृष्टः सः स्वभावः अत्रापि दर्शनीयः अस्ति इति कृत्वा अहं प्रकृतदेवतावाचकं शब्दम् अत्र उच्चारयामि, प्रक्षिपामि इति सः वदति। मैवं तस्य खण्डनं क्रियते। मैवं न हि दृष्टत्वमात्रेण विकृतौ धर्माः आकृष्यन्ते, किन्तु प्रयोजनायैव। इदम् अत्र उच्यते तथा न। अत्र प्रकृतियागात् विकृतियागं प्रति यदा अङ्गानि यदा स्वीक्रियन्ते, इदमेव अतिदेशप्रमाणम् इति उच्यते। अतिदेशप्रमाणवशात् अत्र अङ्गानि स्वीक्रियन्ते इति व्यवहारः अस्ति। प्रकृतिवत् विकृतिः कर्तव्या इति उच्यते। यत्र विकृतियागे अङ्गानि न सन्ति तत्र प्रकृतियागात् अङ्गानि चोदकप्रमाणात् अथवा अतिदेशप्रमाणात् स्वीक्रियन्ते, तदेव प्रकृतिवत् विकृतिः कर्तव्या इति वाक्येन अयं निर्णयः उच्यते मीमांसकैः। तत्र अस्ति केचन नियमाः। अस्य यागस्य प्रकृतियागः कः इति प्रकृतिविकृतिभावनिर्णये अस्ति काचित् शास्त्रमर्यादा। तया मर्यादया अत्र इदं प्रकृतिविकृतिभावः निर्णीयते, तदुत्तरम् अङ्गानि स्वीक्रियन्ते इति स्थितिः। तदा अङ्गानि यदा स्वीक्रियन्ते एतादृश अतिदेशप्रमाणवशात्, तत्र दृष्टत्वमात्रेण वयम् अतिदेशप्रमाणवशात् प्रकृतियागात् विकृतियागं प्रति यदि अङ्गानि आनीयन्ते, प्रयोजनाय न इति यदि उच्यते, केवलं दृष्टत्वमात्रेण उच्यते इति वक्तुं न शक्यते, किन्तु प्रयोजनाय इति वक्तव्यम्। दृष्टत्वमात्रात् न प्रयोजनम् अपि वक्तव्यं। प्रयोजनमस्ति चेदेव
अत्र अतिदेशप्रमाणवशात् प्रकृतियागात् अङ्गम् आगच्छति न तु तस्य अंशस्य पदबोधितत्वेन युष्माकं किञ्चित् प्रयोजनमस्ति प्रकृते तु त्वया प्रयोजनं न वक्तुं शक्यते अत्र तव त्वया सर्व अङ्गानि यदि आनीयन्ते प्रकृतियागात् तर्हि अवश्यं किञ्चित् प्रयोजनं वक्तव्यम् प्रकृते तु प्रयोजनं त्वया तु न किञ्चित् वक्तुं शक्यते अत्र पदान्तरप्रक्षेपेण किञ्चित् प्रयोजनं त्वया वक्तुं न शक्यते यतोहि त्वया किम् अत्र उच्यते अत्र शाब्दबोधसिद्ध्यर्थं पदार्पित एव अंशः अपेक्षितः इति तव निर्बन्धो नास्ति खलु यतोहि शाब्दबोधः यदि अपेक्षितः तर्हि अर्थाध्याहारमात्रम् अपेक्षितम् इति वदता त्वया किमर्थम् अन्यः कश्चन अर्थः शब्दप्रतिपन्नः इति निर्बन्धः क्रियेत न क्रियते च त्वया तर्हि अत्र पदबोधितत्वेन पदं कल्पयित्वा अर्थस्य पदबोधितत्वं सम्पाद्य तव किञ्चित् न प्रयोजनमस्ति तर्हि त्वया तु किञ्चित् प्रयोजनं वक्तुं न शक्यते न तु तस्य अंशस्य पदबोधितत्वेन युष्माकं किञ्चित् प्रयोजनमस्ति अन्वयस्य अन्यथा अपि सिद्धत्वात् शाब्दबोधस्य अन्यथा अपि सिद्धत्वात् तर्हि पश्यतु कथञ्चिदपि इदानीं शब्दकल्पनं कर्तुं न शक्येत केन प्राभाकरेण दृष्टत्वमात्रेण कल्पयितुं न शक्यते इत्युच्यते कुतः प्रयोजनाय एव कल्पनीयं प्रयोजनं तु तव किञ्चित् नास्ति यतोहि अन्वयसिद्धिस्तु अन्यथा एव भवति तर्हि पदकल्पनं त्वया कर्तुमेव न शक्यते इति आशयः परन्तु कर्तव्यं यतोहि ऊहः तवापि सम्मतः अस्ति इदानीम् इदमुच्यते दृष्टत्वमात्रेण यदि कल्प्येत तर्हि कः दोषः इत्यपि इदानीम् अत्र उच्यते प्रयोजनं विना प्रकृतौ कश्चन अंशः दृष्टः इति एतावन्मात्रेण विकृतियागेऽपि सः यदि स्वीक्रियते तर्हि कः दोषः स्यात् इत्येतत् अत्र उच्यते दृष्टत्वमात्रग्रहणे च अवहतगतमेव संस्कारान्तरं दृष्टम् इति अवघातोऽपि कृष्णलेषु कर्तव्यः स्यात् इति दोषः उच्यते पश्यतु इदम् अस्ति अत्र प्रकृतियागे दर्शपूर्णमासयागे व्रीहि नवहन्ति इति एकम् अस्ति वाक्यं व्रीहि उद्देशेन अवहननं विधीयते अस्यैव अस्य दर्शपूर्णमासयागस्य अस्ति कश्चन विकृतियागः आयुष्कामेष्टिः प्राजापत्यं हृदे चरुं निर्वपेत् शतकृष्णलम् आयुष्कामः इति आयुष्कामेष्टि विधायकं वाक्यम् तर्हि अयम् अस्य विधायकम् अयमस्य विकृतियागः आयुष्कामेष्टिः अस्य दर्शपूर्णमासयागस्य विकृतियागः वर्तते परन्तु अत्र अङ्गं किमस्ति इति चेत् कृष्णलम् इति अङ्गं वर्तते कृष्णलं नाम किम् इत्युक्ते सुवर्णखण्डः अयं सुवर्णखण्डः एव विकृतियागे अङ्गं प्रकृतियागे तु अङ्गं किमस्ति इति चेत् व्रीहि इति स्थितिः तर्हि व्रीहेः स्थाने अत्र कृष्णलमिति अङ्गं वर्तते स च सुवर्णखण्डः तर्हि अत्र प्रकृतियागे तु अवहननं विधीयते अवहननं किमुद्देशेन विधीयते इति चेत् तुषविमोकात् विकृतियागे तु तुषविमोकरूपं प्रयोजनं नास्ति यतोहि तुषाः न सन्ति सुवर्णखण्डस्य तर्हि तादृशं प्रयोजनं नास्ति इति कृत्वा अवहननं न क्रियते इति अवहननस्य अतिदेशप्रमाणात् विकृतियागं प्रति प्राप्तिर्नास्ति प्रयोजनाभावात् इति मीमांसकानाम् अस्ति निर्णयः अन्ततो अयं सङ्गृहीतः अर्थः प्रकृतियागात् तादृशानि एव अङ्गानि विकृतियागं प्रति आगच्छन्ति यदि तस्य किञ्चित् प्रयोजनमस्ति यदि प्रयोजनं नास्ति तर्हि तद् विकृतियागं प्रति न आगच्छति तत्र इदम् उदाहरणम् उक्तमस्ति किम् अवहननम् इति अङ्गं प्रकृतियागे दर्शपूर्णमासयागे व्रीहीनाम् अवहननं विहितमस्ति अवहननस्य प्रयोजनम् अस्ति तुषविमोकः तुषविमोकरूपं प्रयोजनं तु विकृतियागे अङ्गभूतस्य तुषविमोकरूपं फलं न लभ्यते यतोहि विकृतियागे आयुष्कामेष्टौ अङ्गमस्ति कृष्णलं सुवर्णखण्डः तर्हि तत्र तुषविमोकरूपं फलं न लभ्यते इति कृत्वा अर्थाम्नाः अस्य अर्थः प्रयोजनं किञ्चित् नास्ति इति कृत्वा अस्य अवहननस्य प्राप्तिर्नास्ति इति सर्वेषाम् इष्टं
प्राभाकराणाम् अपि इष्टं भाट्टानाम् अपि इष्टम् अत्र कृष्णलेषु अवहननं न कर्तव्यम् इत्येव निर्णयः। परन्तु अयं निर्णयोऽपि बाध्येत यदि दृष्टत्वमात्रेण पदार्थाः आकृष्यन्ते तर्हि कृष्णलेषु अपि अवहननं कर्तव्यं स्यात् इति उच्यते। पश्यतु, दृष्टत्वमात्रेण ग्रहणे च अपहतगतमेव संस्कारान्तरं दृष्टमिति अवघातोऽपि कृष्णलेषु कर्तव्यः स्यात्। वाक्यं किञ्चित् श्रद्धया पठनीयम्। अत्र कथमस्ति, दृष्टत्वमात्रेण पश्यतु, प्रकृतियागे व्रीहौ अस्ति संस्कारद्वयम्। एकः संस्कारः अस्ति अवघातः, अपरः संस्कारः अस्ति प्रोक्षणम् इति स्थितिः। विकृतियागे कृष्णले तु किं न आगच्छति, अवहननं न आगच्छति, प्रोक्षणं तु आगच्छति इति स्थितिः। इत्येव खलु स्थितिः। प्रोक्षणस्य तु अदृष्टरूपं प्रयोजनम् अस्ति एव, अवहननस्य तु दृष्टं प्रयोजनं तुषयोर्मोघः नास्ति इति कृत्वा तत् नागच्छति। इदानीं दृष्टत्वमात्रेण यदि अङ्गमागच्छेत् तर्हि अत्र का स्थितिः स्यात्? पश्यतु, प्रकृतौ किं दृष्टम्? अवहनन संस्कार विशिष्ट द्रव्य वृत्ति प्रोक्षणं दृष्टम्। अवहनन संस्कारेण संस्कृतं यदङ्गं तद्वृत्ति प्रोक्षणं दृष्टं। तर्हि विकृतियागेऽपि दृष्टं तत् कर्तव्यं स्यात्। तर्हि किं कर्तव्यम् अन्ततो गत्वा? अवहनन संस्कार संस्कृत अंगवृत्ति प्रोक्षणं विकृतौ अपि कर्तव्यं स्यात् दृष्टमिति कृत्वा। अन्ततो गत्वा तस्य कः अर्थः? कृष्णलेषु अपि अवहननं कर्तव्यं स्यात्। तदानीं कृष्णलं किं भवति? अवहनन संस्कार संस्कृतं भवति। तदुत्तरं तत्र प्रोक्षणं कर्तव्यं। तदानीं प्रकृतौ यद् दृष्टम् अवहनन संस्कार संस्कृत अंगवृत्ति प्रोक्षणं तदत्रापि लब्धं स्यात्। अन्ततो गत्वा अस्य पर्यवसानं किं? विकृतियागेऽपि किं कर्तव्यं स्यात्? अवहननं कर्तव्यं स्यात् इति आक्षेपः विद्यते। इदं तु अनिष्टमेव, यतोहि प्राभाकरेणापि इदं न कर्तव्यम् इत्येव निर्णयः अस्ति तस्य, परन्तु विपरीत एव निर्णयः तदेव उच्यते। दृष्टत्वमात्रेण ग्रहणे च अवहत गतमेव संस्कारान्तरं किं प्रोक्षणादिरूपं संस्कारं दृष्टमिति अवघातोऽपि कृष्णलेषु कर्तव्यः स्यात्। तस्मात् श्रुतार्थापत्या एव ऊहसिद्धिः। अतः ऊहः पदान्तर प्रक्षेपरूपः ऊहः त्वयापि इष्यते। स च ऊहः यदि साधनीयः तर्हि श्रुतार्थापत्तिप्रमाणम् अवश्यम् अङ्गीकर्तव्यम् इति आस्ताम् एतत्। इत्येवम् अत्र अर्थापत्तिप्रमाणस्य निरूपणं समाप्तम् इति अयं भागः निर्दिष्टः समाप्तः। प्रश्नानाम् अवकाशोऽस्ति। आचार्याः, मन्त्रैः एव स्मर्तव्यः इति नियमोऽस्ति। तदनुसारेण मन्त्रैः एव स्मर्तव्यः नाम मन्त्रघटकीभूतः यः पदार्थ प्रकृत अपेक्षितः पदार्थः तत् स्मारकं पदम् अपेक्षितम् इत्यर्थः इत्यपेक्षा। तर्हि प्रकृतौ अग्निशब्दः श्रुतः, अत्र तु सूर्यशब्दः न श्रुतः, नाम अतिदिष्टः मन्त्रः अतिदिष्टो भवति। तर्हि सूर्यशब्दः न श्रुतः इत्यतः प्रकृत अपेक्षित सूर्यदेवता स्मारकः शब्दः अपेक्षितः इति विशिष्य फलमस्ति। तर्हि विशिष्य फलं नास्ति इति कृत्वा तैः नाम पूर्वपक्षे आक्षिप्तं किल, सः आक्षेपः न सङ्गच्छते किल पूर्वपक्षे। कुतः न सङ्गच्छते? न तत्र तैः तेभ्यः उक्तं तत्र ऊहः तावत् प्रकृते क्रियते इति ऊहा सम्भवः उक्तः अस्माभिः तेषां मते। परन्तु ऊहस्य सम्भवः तेषां मते वर्तते। किमर्थं नाम विशिष्य प्रयोजनमस्ति। किं प्रयोजनम् इति चेत् स्मारकत्वं, देवतायाः स्मारकत्वम् इति पदस्य प्रयोजनं। मन्त्रैः एव स्मर्तव्यः इति नियमविधेः सिद्ध्यर्थं, नियमविधिसिद्धिः प्रयोजनम् इति वक्तुं शक्यते। तत्र प्रयोजनं प्राभाकरमते स्थित्वा यदि ऊहः साधनीयः स्यात् तर्हि अयमेव मार्गः अस्ति इत्येव वदामि। इदानीं तु प्राभाकरमत उपपादनार्थम् अयं ग्रन्थो न प्रवृत्तः। परन्तु यदि प्राभाकरणे एतदुपरि कोटिक्रमः यदि वक्तव्यः स्यात् तर्हि तादृशं प्रयोजनं यत्
उच्यते तादृशं प्रयोजनं तैरपि वक्तुं शक्यते अन्वयसिद्धिस्तु यद्यपि यतोहि मीमांसकैरपि तदेव खलु उच्यते आमाम् उपकारः कः कीदृशः दृष्टः इति चेत् देवतावाचकशब्दघटितवाचकशब्देन प्रकृतदेवताप्रकाशः इत्येव उपकारः अतएव खलु पाठैरपि लक्षणापि स्वीकर्तुं शक्यते खलु अग्नये जुष्टं निर्वपामीति आगतस्य मन्त्रस्य अग्निपदस्य लक्षणा कुतो न स्वीक्रियते इति चेत् शक्तिवृत्त्या तत्र देवताप्रकाशनम् इति उपकारः दृष्टः अस्ति तर्हि सः एव अत्र उपकारः भवेत् इति या युक्तिः भाटैः उच्यते सा युक्तिः ग्रन्थाकरैरपि वक्तुं शक्यते इत्येव अहं चिन्तयामि एतदुपरि सः कोटिः भवितुमर्हति इत्येव ममापि चिन्तनम् यदि कृतार्थापत्तिः नापेक्षिता इति सर्वत्र नापेक्षिता वेदे तु विनिगमकम् अस्ति कृतापत्ति नाम परन्तु एकमस्ति परन्तु एकं तु वर्तते इदानीं पश्यतु इदानीं खण्डनं तावत् श्रुतार्थापत्तित्वसम्भवो गत्वा अपेक्षितमेव अन्यथा तु तस्य अध्याहारस्य एवं शाब्दबोधस्तु यदि अपेक्षितः अन्यत्र स्थलेषु यद्यपि शाब्दबोधं सम्पादयितुम् अयम् ऊहं न करोति तथापि प्रयोजनान्तरं तु प्रकृते लभ्यते परन्तु पश्यतु यत्र शाब्दबोध एव प्रयोजनं तत्र किं क्रियते प्राभाकरेण द्वारं द्वारम् इत्यादि स्थले इदानीम् अन्यत् किञ्चित् प्रयोजनं न वक्तुं शक्यते तत्र शाब्दबोधः अपेक्षितः तर्हि तत्र पदार्पित एव अर्थः यदि पदार्थान्तरेण यदि अन्यादिति नियमः अस्ति तर्हि किं क्रियते अवश्यं पदं तु अपेक्षितमेव खण्डनं तु पूर्वं कृतं शाब्दमेव शाब्देन अन्वेति तादृशी युक्तिस्तु न खण्डिता भवति कृत्वा अस्मिन् अंशे एव अवश्यं श्रुतार्थापत्तिः द्रष्टव्या श्रुतार्थापत्तिः अवश्यम् अपेक्षिता इति तु साधितम् आचार्य शाब्दः एव न हि अशाब्दः शाब्देन अन्वयं प्राप्नोति इति नियमः किमर्थम् अङ्गीक्रियते शास्त्रकारैः विशिष्य अनुभवः तथा अस्ति इदानीं पश्यतु इदानीम् अहं कश्चन मां प्रति उक्तवान् देवदत्तः गृहे अस्ति इति तस्मिन्नेव काले अहं घटं चक्षुरिन्द्रियेण पश्यन् अस्मि तदानीम् अथवा प्रमाणान्तरेण दैवाद्वा कश्चन अर्थः यदि उपस्थितः तस्य अर्थस्य भानं शाब्दबोधे न दृश्यते देवदत्तः गृहे अस्ति घटश्च इति ज्ञानं न जायते असम्बद्धत्वादेव न अन्वयं प्राप्नोति इति वदामः प्रकृते असम्बद्धः इति मया ज्ञायते अतः अन्वयं न प्राप्नोति देवदत्तः गृहे विद्यमानस्य घटस्य किञ्चित् सावाराधिकरण्यरूपः सम्बन्धः सम्बन्धोऽपि स्यात् खलु कदाचित् कुतः नास्ति स्यादेव कश्चन देवदत्तसम्बन्धी एव घटः मया दृष्टः सम्बन्धोऽपि स्यात् तस्यापि घटस्य भानं न इष्टम् अतः अशाब्दं तु शाब्देन न अन्येषामपि प्रश्नानाम् अवकाशोऽस्ति प्रायः प्रश्नाः न सन्ति इत्येव चिन्तयामि यदि प्रश्नाः सन्ति तर्हि ग्रूप् मध्ये स्थापयितुं शक्यते सर्वेभ्यो नमः सारस्वतग्रन्थाध्ययनमाला इति शीर्षिकायां या कार्यशाला आरब्धा तत्र द्वितीये कुसुमे मानमेयोदये ग्रन्थस्य पाठः प्रचलति तत्र अर्थापत्तिप्रमाणं पाठितवद्भ्यः कार्तिकाचार्येभ्यः कर्णाटकविश्वविद्यालयपक्षतः वेदविज्ञानशोधसंस्थानपक्षतः वेदविज्ञानगुरुकुलपक्षतः च हार्दान् धन्यवादान् समर्पयामि आचार्यमतपाथोदो बालानपि निनीशितां भीमताङ्कोऽपि गोपालपोतः पोत इवास्तु नः